स्राव्यः सं सं क्लीं क्लीं ब्लूं ब्लूं द्रां द्रां द्रीं द्रीं द्राव्य द्राव्यः बाहुबलिस्वामिः परमजनदेवाय दिव्यमः छत्रत्रयधारणं करोमि स्वाहा मण्डलं दोद्दबिरादिपत्रं सत्प्रातिहार्याणि जिनेश्वराणां कमलवकुलमालोत्पुल्लकल्लारमलिः कुमुदकुर्वद्युतिका केतकिना मरुवचनः मालती चम्पकानां जिन चरणपुरस्तातञ्जलिं प्रोक्ष्पामः बाहुबलिस्वामिः परमजनदेवाय दिव्यमः पुष्पवृष्टिं कुरु नमः स्वाहा अशोकवृक्ष सुरपुष्पवृष्टि दिव्यध्वनिश्चापरभासनञ्च भामण्डलं दुन्दुबिरादिपत्रं सत्प्रातिहार्याणि जिनेश्वराणां कमलवकुलमालोत्पुल्लकल्लारमलिः कुमुदकुर्वद्युतिका केतकिना मरुवचनः मालती चम्पकानां जिन चरणपुरस्तातञ्जलिं प्रोक्ष्पामः सिद्धेभ्यः वो नमः सिद्धेभ्यः वो नमः सिद्धेभ्यः ओम नमो अरिहंताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्जायणं नमो लोये सवसावणम् ओम श्रीकंठोद्भव कर्दमे सुरुचिरे कर्पूरचूर्णैर्मितैः सम्मिश्रैरतिगन्धे नवृत्तिकासारकोपादिभिः पातोभिः परिपूरितेन कलशेन अन्तस्तेनात्मनां शान्त्यर्थं महाशान्तिमन्त्रपठनैर्देवं जिनं स्नापयतः ओम नमो अर्हते भगवते श्रीमते वृषभादि वर्तमानकलः चतुर्विंशतितीर्थंकर स्वामिनः बाहुबलिस्वामी परमजनदेवाय कठिन कमठोपसर्गः पार्श्वनाथ तीर्थंकर स्वामिनः श्रीमद्रत्नत्रयालंकृताय दिव्य तेजोमूर्ति नमः प्रभामंडलमंडिताय द्वादश गणप्रवेष्टिताय शुक्लध्यानपवित्राय सर्वज्ञाय स्वयंभुवे सिद्धाय बुद्धाय परमात्मने परमसुखाय त्रिलोकमहिताय अनंत संसार चक्रपरमर्दनाय अनंत ज्ञानाय अनंत दर्शनाय अनंत वीर्याय अनंत सुखाय सिद्धाय बुद्धाय त्रैलोक्यवशंकराय सत्यज्ञानाय सत्यब्रह्मणे धरणेन्द्र प्रणामंडलमंडिताय उपसर्गविनाशनाय घातिकर्मक्षंकराय अजराय अमराय अभवाय चतुसंगस्य समस्त मुनि आरिका समूहस्य स्वस्ति श्रीमद अभिनव चारकीर्ति भट्टारक भट्टाचार्य महास्वामीजी नामधेयस्य गोष्ठिकुटंतः उपस्थित समस्त श्रावका श्राविका भव्य जनानां अभिनंदन जैन नामधेयस्य सुमन जैन नामधेयस्य मनीष जैन नामधेयस्य रचना जैन नामधेयस्य कृतिका जैन नामधेयस्य अचिंत सिंघवी नामधेयस्य तस्य कुटुंबवर्गाणां सुमेर चंजी जैन नामधेयस्य अभिषेक जैन नामधेयस्य राजा जैन नामधेयस्य निक्की जैन नामधेयस्य निशंत जैन नामधेयस्य अनूप जैन शालू जैन नामधेयस्य तस्य कुटुंबवर्गाणां मम अस्माकम् अपमृत्युं चिंदा विदमिंद हंतुकामं चिंदा विदमिंद रतिकामं चिंदा विदमिंद बलिकामं चिंदा विदमिंद क्रोधं चिंदा विदमिंद वैरं चिंदा विदमिंद पापं चिंदा विदमिंद वायुधारणं चिंदा विदमिंद अग्निभयं चिंदा विदमिंद सर्वशत्रुभयं चिंदा विदमिंद सर्वोपसर्गं चिंदा विदमिंद सर्वविघ्नं चिंदा विदमिंद सर्वभयं चिंदा विदमिंद सर्वराजभयं चिंदा विदमिंद सर्वचोरभयं चिंदा विदमिंद सर्वदुष्टभयं चिंदा विदमिंद सर्वसर्पभयं चिंदा विदमिंद सर्ववृश्चिकभयं चिंदा विदमिंद सर्वग्रहभयं चिंदा विदमिंद सर्वव्याधिं चिंदा विदमिंद सर्वदोषं चिंदा विदमिंद सर्वढामरं चिंदा विदमिंद सर्वपरमंत्रं चिंदा विदमिंद सर्वात्मघातं चिंदा विदमिंद सर्वपरघातं चिंदा विदमिंद सर्वकुक्षिरोगं चिंदा विदमिंद सर्वशूलरोगं चिंदा विदमिंद सर्वशिरोरोगं चिंदा विदमिंद सर्वाक्षिरोगं चिंदा विदमिंद सर्वज्वररोगं चिंदा विदमिंद सर्वनरमारीं चिंदा विदमिंद सर्वगजमारीं चिंदा विदमिंद सर्व अश्वमारीं चिंदा विदमिंद सर्वगोमारीं चिंदा विदमिंद सर्वमहिषमारीं चिंदा विदमिंद सर्वाजमारीं चिंदा विदमिंद सर्वसस्यमारीं चिंदा विदमिंद सर्वधान्यमारीं चिंदा विदमिंद सर्ववृक्षमारीं चिंदा विदमिंद सर्वगुल्ममारीं चिंदा विदमिंद सर्वफलमारीं चिंदा विदमिंद सर्वपुष्पमारीं चिंदा विदमिंद सर्वलतामारीं चिंदा विदमिंद सर्वपत्रमारीं चिंदा
బిదిమింద సర్వ రాష్ట్రమారీం చింద బిదిమింద సర్వ దేశమారీం చింద బిదిమింద సర్వ విషమారీం చింద బిదిమింద సర్వ క్రూర రోగ భయవేత్తల శాకిని ఢాకిని భయం చింద బిదిమింద సర్వ వేదనీయం చింద బిదిమింద సర్వ మోహనీయం చింద బిదిమింద సర్వ అపస్మారం చింద బిదిమింద సర్వ దుర్భగం చింద బిదిమింద ఓం సుదర్శన మహారాజాదిరాజ చక్ర విక్రమ సర్వ తేజోబల శౌర్య వీర్య వశం కురుకురు సర్వ జనానందనం కురుకురు సర్వ రాజానందనం కురుకురు సర్వ జీవానందనం కురుకురు సర్వ గోకులానందనం కురుకురు సర్వ గ్రామ నగర ఖేడ కర్వడ మడంబ పత్తన ద్రోణముఖ జనానందనం కురుకురు సర్వలోక సర్వదేశ సర్వవశం కురుకురు సర్వానందనం కురుకురు సర్వ దుఃఖం దహదహ సర్వ దుఃఖం పచపచ పాచయ పాచయ కుట్ట కుట్ట శీఘ్ర శీఘ్ర సర్వ వశ మానియ హూం फट स्वाहा यत्कम त्रिशुलोकेशो व्याधि व्यसनवर्जितम अभयम क्षेममार्ग्यम स्वस्तिरस्तो विधीयते है कल्याणमस्तकमलाभमिके सुदास्तो है दीर्घायुरस्तु कुलगोत्र समृद्धिरस्तो है आरोग्यमस्तु विमतार्थः फलाप्तिरस्तो है भद्रम तवास्तु हो जिनपुंगवः भक्तिरस्तो है श्रीमद् जैन जनार्जित प्रकटित स्वाध्याय रत्नाकरा है सद्धर्मामृत शुष्करो लावण्य रत्नाकरा है मोक्ष द्वार कवाट पाटन बढ़ोम प्रध्यान रत्नाकरा है भौमो भूरि गुणाकरो हो विजेते योगींद्र रत्नाकरा है। ओम नमो अरहते भगवते श्रीमते प्रक्षीणा शेष दोष कल्मषाय दिव्य तेजो मूर्ति नमः श्री बाहुबली स्वामिनः श्रीमद् शांतिनाथाय शांतिकराय सर्व पाप प्रणाशनाय सर्व विघ्न विनाशनाय सर्व रोग अपमृत्यु विनाशनाय सर्व क्षाम ढामर विनाशनाय ओम भ्रां ह्रीं भ्रूं भ्रवं ब्रह चतुसंगस्य समस्त मुनि आर्का समूहस्य स्वस्ति श्रीमद् अभिनव चारकीर्ति भट्टारक पट्टाचार्य महास्वामीजी नामधेयस्य गोष्ठी कुटंतः समस्त श्रावका श्राविका भव्य जनानां अभिनंदन नामधेयस्य सुमन नामधेयस्य मनीष जैन नामधेयस्य रचना नामधेयस्य कृतिका जैन नामधेयस्य अंचित सिंघवी नामधेयस्य तस्य कुटुंबवर्गाणां श्री सुमेरचंदी जैन नामधेयस्य अभिषेक जैन नामधेयस्य राजा जैन नामधेयस्य निक्की जैन नामधेयस्य निशांत जैन नामधेयस्य अनूप जैन नामधेयस्य शालू जैन नामधेयस्य तस्य कुटुंबवर्गाणां समस्त दुरित ग्रहव्याधिः विघ्नोपद्रवः शांतिं कुरुकुरु तुष्टिं कुरुकुरु पुष्टिं कुरुकुरु आयुरारोग्यं कुरुकुरु आयुष्यं वरदे वरदे स्वाहा संपूजकानां प्रतिपालकानां यतीन्द्र सामान्य तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञां करोतु शान्तिं भगवान् जिनेन्द्रः करोतु शान्तिं भगवान् जिनेन्द्रः करोतु शान्तिं भगवान् जिनेन्द्रः क्षेमं सर्वप्रजानां प्रभोत बलवान् धार्मिको भूमिपालः काले काले च सूरुष्टिम् इतरतमगभां व्याधिहो यान्तनाशनं दुर्भिक्षं चोरमारिः क्षणमपि जगतान्मास्पभू जीवलोके है जैनेन्द्रं धर्मचक्रं प्रभव सत्वं सौरसज्ञ प्रदायी है प्रध्वस्तगातिकर्मणः केवल ज्ञानभास्कराः कुर्वन्त जगतः शान्तिं हें वृषभाध्याय जिनेश्वराः कुर्वन्त जगतः शान्तिं हें वृषभाध्याय जिनेश्वराः कुर्वन्त जगतः शान्तिं हें वृषभाध्याय जिनेश्वराः ओम नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो उवज्झायाणं नमो लोये सवसाहुणं जय बोलो बाहुबली भगवान की जय जय ओम जय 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 अमंतक जय जय अनुष्कलंकलक बहोम जय जय तीर्थंकर जय जय है देव में समदद्यः जय दुरित विनाश नमस्ते वरभव्यांबो जय सूर्य नमस्ते स्मरदर्प हर नमस्ते वरगुण चिंतामणि धीर नमस्ते है ओम पूर्ण स्वर्णगिरीन्द्र मस्तकल सन्माणिक्य बाबाशिते है पीटेर पांडक नामधेयर शुभगेर जन्म अभिषेकोत्सवे है देवेंद्र शुभमानसै निर्वित है संसार संताप प्रतिभा पातु जिनेश्वर भगवान सचराविकेयां सभा आहार्य प्रातिहार्य प्रकटित महिमान दिवादि भूष श्री बाहुबली स्वामिनः भूष श्री शांतिनाथः प्रतित गुणगणरम्यलीलासगम्यः पातुषय कलपः कलितुसुचयः संजिता गण्यपुण्यः अभिनंदन जैन नामधेयस्य सुमन जैन नामधेयस्य मनीष जैन नामधेयस्य रचना जैन नामधेयस्य कृतिका जैन नामधेयस्य अंचित सिंघवी नामधेयस्य समस्त कुटुंबवर्गाणां समस्त दुरित ग्रहव्याधिः विघ्नोपद्रवः शांत्यर्थವಾಗಿ ಮಾಡಿಸುವಂತಹ श्रीमद् बाहुबली जिनेश्वरर्गे महाअभिषेक महोत्सवे सावधानां भवन्तो येनो अद्रुतं भव्य जगद्भवाब्धेरभ्युद्धृतमेन दुरन्तमेनः पूर्णार्थमर्हन्तिमिहाभिषेक्तं तत्पूर्णकुम्भं यमुद्रामः कलशोद्धारणं करोमि नमो अर्हते स्वाहा
ओम यज्ञानादिमहत्वनिर्जितमहत्वकोशमित्यामजन् व्याजात्तन्वपिशिञ्चतेह जन्मिहीत्याविष्कृतोशङ्ककैः अचोचेतरपिशीतलैः समुद्रैः तीर्थोपनितर्जलैः शान्ति अपादितः वारिमूर्तिमनघं देवं जिनं स्नापयत्वः ओम ह्रीं श्रीं क्लीं अय्यमर्हन् बाहुबलिस्वामी परमजनदेवाय दिव्यमाः पवित्रतरः जलाभिषेकं करोमि स्वाहा। नमो अर्हते ओम ह्रीं श्रीं मर्हणं सह त्रैलोक्य स्वामिनः बाहुबलिस्वामिः परमजनदेवाय दिव्यमाः पवित्रतरः जलाभिषेकं करोमि नमो अर्हते स्वाहा पवित्रतरः जलाभिषेकं करोमि नमो अर्हते स्वाहा यज्ञानादिमहत्वनिर्जितमः त्वकोशमेत्यहामसन्न्याजहातन्वभिः सिञ्चति हजनमिहीत्याविष्कृतोषन्तैः अचाचेतरपिशीतलैः समुद्रैः तीर्थोपनितर्जलैः शान्त्यापादितः वारिमूर्तिमनघं देवं जिनमः स्नोपयत्वः ओम ह्रीं श्रीं क्लीमयमर्हन् वं मं हं सन्तन्पं हं सह त्रैलोक्यस्वामिनः दिव्यमः पवित्रतरः जलाभिषेकं करोमि चंदन तंदुल पुष्पकै चरुसुदीप सुधूपफलार्घ्यकै धवल मंगल गान रवांकुले जिनग्रहे जिननाथमहं यज ओम ह्रीं श्रीं क्लीं अय्यमर्हन् बाहुबलिस्वामी परमजनदेवायः जलाभिषेकमुक्तायः दिव्यमः अर्घ्यं निर्वपामिति स्वाहा शान्तः शान्तिधरं करोद्व्यः परिः पुष्पाञ्जलिं निर्वपामितेः स्वाहा ओम जय आकृष्टत्वाः ममर्तकैरसदृशं देवस्य सेवा कृते मत्वेतिः स्वयमे स्नपयति क्षीराम्बुराशेर्ध्रुवम् इत्युद्भावितशङ्कनै बहुशुभै क्षीरैर्जनं स्नापयत्वः क्षीराभास्रतनं सुमेर्शिखरेः क्षीराभिषेकाप्तयेः ओम ह्रीं श्रीं क्लीं अय्यमर्हन् वं मं सन्तर्पं हं सह त्रैलोक्य स्वामिनः बाहुबलिस्वामिः परमजनदेवाय दिव्यमाः पवित्रतरः क्षीराभिषेकं करोमि स्वाहा पवित्रतरः क्षीराभिषेकं करोमि स्वाहा आकृष्टत्वाः ममर्तकैः रसदृशं देवस्य सेवा कृतेः मत्वेतिः स्वयमेतितं स्नापयति क्षीराम्बुराशेर्ध्रुवम् इत्युद्भावितशङ्कनै बहुशुभै क्षीरैर्जनं स्नापयत्वः क्षीराभास्रतनं सुमेर्शिखरेः क्षीराभिषेकाप्त्येः ओम ह्रीं श्रीं क्लीं अय्यमर्हन् वं मं हं सन्तन्पं हं सह त्रैलोक्यस्वामिनः बाहुबलिस्वामिः परमजनदेवाय दिव्यमाः पवित्रतरः क्षीराभिषेकं करोमि स्वाहा आकृष्टत्वाः ममर्तकैरसदृशं देवस्य सेवा कृतेः मत्वेतिः स्वयमेतितं स्थापयति क्षीराम्बुराशेर्ध्रुवम् इत्युद्भावितः शङ्कनैः बहुशवैः क्षीरैर्जनं स्नापयत्वः क्षीराभास्रतनं सुमेर्शिखरेः क्षीराभिषेकाप्तयः ओम ह्रीं श्रीं क्लीं अय्यमर्हन् वं मं हं सन्तन्पं हं सह त्रैलोक्यस्वामिनः एकसराट बाहुबलिस्वामिः परमजनदेवाय दिव्यमाः पवित्रतरः क्षीराभिषेकं करोमि स्वाहा आकृष्टत्वाः ममर्तकैरसदृशं देवस्य सेवा कृतेः मत्वेतिः स्वयमेतितं स्थापयति क्षीराम्बुराशेर्ध्रुवम् इत्युद्भावितशङ्कनै बहुशुभै क्षीरैर्जनं स्नापयत्वः क्षीराभास्रतनं सुमेर्शिखरेः क्षीराभिषेकाप्तयेः ओम ह्रीं श्रीं क्लीं अय्यमर्हन् हं सह त्रैलोक्यस्वामिनः दिव्यमाः पवित्रतरः क्षीराभिषेकं करोमि स्वाहा चन्दन तंदुल पुष्पकै चरुसुदीप सुधूपफलार्घ्यकै धवल मंगल गान रवांकुले जिनग्रहे जिननाथमहं युज ओम ह्रीं श्रीं क्लीं अय्यमर्हन् बाहुबलिस्वामी परमजनदेवायः हरितचूर्णाभिषेकमुक्तायः दिव्यमः अर्घ्यं निर्वपामिति स्वाहा
शान्तः शान्तिधरं करोद्भ्यः परिः पुष्पाञ्जलिं निर्वपामि ते स्वाहा मध्यस्थापितचारुभूषितमः बृहत्कुम्भीयगन्धाम्बसान् सौरभ्यावृताः चञ्चरी कनचैः पङ्कः पुनदक्षमां स्वामुद्घोषिति वः शक्तिमभितः भव्यात्मनाम्बुरिणां गङ्गाव्यमरः योपमेन जगताः मिशं जिनं स्नापयत्वः ॐ ह्रीं श्रीं क्लीं अयमर्हन् वं मं हंसन्तन्पं हंसः त्रैलोक्यस्वामिनः बाहुबलिस्वामी परमजनदेवाय दिव्यमः गन्धाभिषेकं करोमि स्वाहा भूषितमः बृहत्कुम्भीयगन्धः अम्बसानः सौरभ्यावृताः चञ्चरी कनचैः पङ्कापनदक्षमां स्वामुद्घोषितिवः शक्तिभवितः भव्यात्मनाम्बुरिणां गङ्गाव्यमरः योपमेन जगतः मीशं जिनमः स्नापयत्वः ॐ ह्रीं श्रीं क्लीं अयमर्हन् वं मं हंसन्तन्पं हंसः त्रैलोक्यस्वामिनः बाहुबलिस्वामी परमजनदेवाय दिव्यमः गन्धाभिषेकं करोमि स्वाहा सिद्धार्थपूर्वनन्द्याव स्वस्तिकाधीरनन्दैः हेमपात्रं प्रसुतं विश्वनाथां प्रत्यानन्दर्घ्यमुद्धारयामि यह विधि मंगल आरती कीजे पंच परम पद भज सुख लीजे पहली आरती श्री जिन राजा भवदधि पार उतार जिहाजा दूसरी आरती सीधन केरी सुमरन करत मिठे भव फेरी तीसरी आरती सूर मुनिंदा जन्म मरण दुख दूर करिंदा चौथी आरती श्री उवझाया दर्शन देखत पाप बलाया पांचमी आरती साधु तिहारी कुमति विनाशन शिव अधिकारी छठी 11 प्रतिमाधारी श्रावक बंधु आनंद सातमी आरती श्री जिनवाणी ज्ञानक स्वर्ग मुक्ति सुख धानी आठमी आरती बाहुबली स्वामी करे तपस्या मोक्षगामी पूजा करके आरती कीजे अपनो जन्म सफल कर लीजे जो कोई आरती करे करावे सुर नर नारी अमर पद पावे यह विधि मंगल आरती कीजे पंच परम पद भज सुख लीजे ओम जयनाथ जय जिनेश्वर जय जया कंदर्पतुंदनः जय नष्टघातिकर्मणः जय जया देवेंद्र वृंदवंदित चरणः ओम ह्रीं श्रीं क्लीं अयमर्हन् एकसराट् बाहुबलिस्वामी परमजनदेवाय दिव्यमः पूर्णार्घ्यं निर्वपामि ते स्वाहा धवल मंगल गान रवांकुले जिनग्रहे जिननाथमहं यज ओम ह्रीं श्रीं क्लीं अयमर्हन् वं मं हंसन्तन्पन् बाहुबलिस्वामी परमजनदेवाय दिव्यमः क्षीराभिषेकमुक्तायः दिव्यमः अर्घ्यं निर्वपामिति स्वाहा शान्तः शान्तिधरं करोद्भ्यः परिपुष्पाञ्जलिं निर्वपामि ते स्वाहा